दूर्मिर्मधुमा उदारदुपां सुनासममृतत्वमानटे घृतस्य नाम गुह्यं यदस्ति जिह्वा देवानाममृतस्य नाभिः वयं नाम प्रब्रवामा घृतस्यास्मिन् यज्ञे धारयामानमोभिः उपब्रह्मासेन वच्छस्य मानं चतुशृङ्गोपमेद्गौरयेतत् चत्वारिशृङ्गात्रयो अस्य पादा द्वे शीर्षे सप्तहस्तासो अस्य त्रिधा बद्धो वृषभोरो रवीति महो देवो मर्त्याविवेश त्रिधा हितम् पणिभिर्गुह्यमानम् गविदेवासो घृतमन्वविन्दन् इन्द्रयेकम् सूर्ययेकम् दजानवेनादेकम् स्वधयानिष्टचक्षुः एतार्षन्ति हृद्यात् समुद्राच्छतव्रजादिपुनानापचक्षे घृतस्य धारा अभिजागसीमिहिरण्ययो वेदसो मध्य आसाम् सम्यक् स्रवन्ति सरितो नधेना अन्तर्हृदा मनसा पूजमानाः एते अर्षन्त्योर्मयो घृतस्य मृगादिवक्षिपणोरीषमाणाः सिन्धोरिवप्राध्वरेषु घनासोपातः प्रमियः पतयन्ति जह्वाः घृतस्य धारा अर्षोलवाजी काष्ठा भिन्दन्नोर्मिभिः पिन्वमानः अभिप्रवन्तसमाने वयोषाः कल्याण्या अस्मयमानासो अग्निम् घृतस्य धारा समिधो न सन्ततायुषाणो हर्यति जातवेदाः कन्या इव वहतुमे तवावो अञ्जम् जाना अभिचाकसीमि यत्र सोमः सूयते यत्र यज्ञो घृतस्य धारा अभितत्पवन्ते अभ्यर्षत सुष्टुतिम् गव्यमादिमस्मासु भद्राद्रवीणानि धत्त इमम् यज्ञम् न यत देवता नो घृतस्य धारा मधुमत्पवन्ते धामन्ते विश्वम् भुवनमधिश्रुतमन्तः समुद्रे हृद्या अन्तरायुषि अवामनीके समिथेजाभृतस्तमस्यामधुमन्तन्तपूर्णिम् विश्वेश्वराय नमः अपोध्यग्निः समिधाजनानाम् प्रतिधेनुमीवायति मुषासम् जह्वायेव प्रभजामुज्जिहानाः प्रभानवस्सिस्रतेन कमच्छ अपोधिहोता यजथाय देवानूर्ध्वो अग्निः सुमनाः प्रातरस्थात् समिद्धस्य रुषदर्शिवायो महान् देवस्तमसो निरमोचि यदीम् गणस्य रसनामजीकः सुचिरम् के शुचिभिर्गोभिरग्निः आदक्षिणायुज्यते वा जयन्त्युत्थानामूर्ध्वो अजयद्युगोभिः अग्निमच्छादेव यताम् मनांसि चक्षुंषि वसूर्ये सञ्चरन्ति यदीम् सुवाते उषसा विरूपे श्वेतो बाजीगायते अग्रे अह्नाम् जनिष्ठहिजेन्यो अग्रे अह्नाम् हितो हितेष्वरुषो वनेषु दमे दमे सप्तरत्नादधानोऽग्निर्होतानिषसाताजीयान् अग्निर्होतान्यसीदज्जीयानुपस्थे मातुः सूरभावु लोके युवा कविः पूर्वनिष्ठऋतावा धत्ता कृष्टीनामुतमध्ययुद्धः प्रणत्यम् विप्रमध्वरेषु साधुमग्निम् होतारमीणते नमोभिः आयस्तता नरोदसीलतेन नित्यम् मृजन्ति वाजिनम् घृतेन मार्जाल्यो मृज्यते स्वेदमूल
सूनाः कविप्रशस्तो अतिथिः शिवोराः सहस्रशृङ्गो वृषभस्ततो जा विश्वाङ्गग्ने सहसाप्यास्यन्यान् न सद्यो अग्ने अत्येष्यन्यानाभिर्यस्मै चारुतमो बभूथ जीवेन्यो वपुष्यो विभावाः प्रियो विसामतिथिर्मानुषीणाम् तुभ्यम् भरम् दीक्षितयो यविष्ठबलिमग्ने अन्तितवोतदूरात् आबन्दिष्टस्य सुमतिम् चीगिद्धि बृहत्ते अग्ने महि शर्म भद्रम् आद्यरथम् भानुमो भानुमन्तमग्ने तिष्ठ यजतेभिः समन्तम् विद्वान् पथीनामुर्वा अन्तरिक्षमेह देवान्धविरद्याय पक्षि अवोचामकवये मेध्याय वचो बन्दारो वृषभाय वृष्णे कविष्ठिरो नमसा स्तोममग्नौ दिवीव रुक्ममूर्व्यम् च मश्रेत् कुमारम् माताजूपतिः समुब्धम् गुहा बिभर्ति न दधाति पित्रे अनीकमस्य न मिनज्जनासः पुरः पश्यन्ति निहितमरतौ कमेतम् त्वम् यूपते कुमारम् पेशी बिभर्षि महिषी जजान पूर्वीर्घगर्भस्वरतो भवर्धा पश्यन् जातम् यदसूतमाता हिरण्यदन्तम् सुजीवन्नमाराक्षेत्रातपस्यमायुधामिमानम् दारो अस्मा अमृतम् विदर्क्वत्किम् मामनीन्द्राः क्रीडवन्ननुक्थाः क्षेत्रातपस्यम् सनुतश्चरम् तम् सुमध्यूथन्न पुरुषोभमानम् न दाग्रभ्रन्न जनेष्टहिरः परिग्नीरिद्यूपतयो भवन्ति के मे मर्यकम् विजवन्तगोभिर्न येषाम् गोपारनश्चिदास ययीम् जगृहुरवते सृजन्त्वा जातिपश्वपुपनश्चिकित्वान् वसाम् राजानम् वसतिम् जनानामरातयोनिधर्मर्त्येषु ब्रह्माण्यत्रेरवतम् सृजन्तु निन्दितारो निन्द्यासो भवन्तु सुनश्चिच्छेमम् निदीतम् सहस्राद्यूपादमुञ्चो असमिष्टहिषः एवास्मदग्ने विमुग्धिपासान् होतश्चिकित्वजिहतु निषद्य नीयमानो अपहिमदय्ये प्रमे देवानाम् व्रतबाहूवाच इन्द्रो विद्वान् अनुहित्वा चक्षते नागमग्ने अनुशिष्ठ आगा ज्योतिषा बृहता भात्यग्निराविर्विश्वानि कृणुते महित्वा रादेवीर्मायाः सहसे दुरे वासिसीते शृङ्गे रक्षसे विनिक्षे उत स्वानासो दिविषन् भग्ने स्तिग्मायुधा रक्षसे हन्तबाहु मदेजितस्य प्ररुजन्ति भामानवरन्ते परिबाधो अदेवीः एदम् ते स्तोमम् तु विजातविप्रोरथन्नधीरस्वपा अदक्षम् यदीदग्ने प्रदित्वम् देवहर्यास्वर्वतीरपयेनायजेम ग्रीवो वृषभो वा वृधानो शत्वा हर्यः समजातिवेदाः इतीममग्निममृता अवोचन् परिजिष्मते मनवेशन्मायम् सद्धविष्मते मनवेशन्मायम् सत् त्वमग्ने वरुणो जायसे यत्त्वम् मित्रो भवसि यत्समिद्धः ते विश्वे सहस्रपुत्र देवास्त्वमिन्द्रो दाशुषे मर्त्याय त्वमर्यमा भवसि यत्कनीनाम् नाम स्वधावन् गुह्यम् बिभर्षि अञ्जन्ति मित्रम् सुधीतम् न गोभिर्यद्दम्पती समानसा कृणोषि तव श्रिये मरुतोः मज्जयन्तरुद्रयत्तेजनीमचारु चित्रम्
पतम् यद्विष्णोः रूपमम् निधाजितेन पासि गुह्यम् नाम गोनाम् तपस्त्रिया सुदृशो देवदेवाः पुरोदधाना अमृतम् सपन्त होदारमग्निम् मनुषो निषेदुर्दशस्यन्त कुसिजः संसमायोः न त्वद्भूता पूर्वो अग्ने यजीयान्नकाव्यैः परो अस्ति स्वधावः विशश्च यस्य अतिथिर्भवासि स यज्ञेन वनवद्देवमर्तान् वयमग्ने वनिजामत्वोताः वसूयवो हविषा बुध्यमानाः वयम् स मर्ये विदथेष्वह्नाम् वयम् राजा सहसस्पुत्रमत्तान् यो नागो अभ्येनो भरात्यधीरमगसम् से दधात जहीचीकित्तो अभिषस्येतामग्ने यो नो भक्षयति ध्वजेन त्वामस्याभ्युषी देवपूर्वे दूतम् कृण्पालायन्तव्यैः संस्थेयदग्नयीयसेरजीनाम् देवो मर्त्यैर्वसुभिरुध्यमानः अपस्पृथिपितरम् ज्योति विद्वान् पुत्रो यस्ते सहसस्सु न भूहे कदाचिकृत्तो अभिचक्षसेनोऽग्ने कदाकृतचिद्यातयासे भूरिणामवन्दमानो दधाति पिता वसो यदि गज्जोषयासे कुमिद्देवस्य सहसा जगानः सुम्नमग्निर्वनते वावृधानः त्वमङ्गजरितारञ्जविष्ठविश्वान्यग्ने दुरितादिवर्षि सेनादृश्रम् नृपभोजनासो ज्ञातकेतावृजिनः भूवन् इमे यामासस्त्वद्रिगभूवन्वसमे पातदिदागो अवाचि नाहायमग्निरभिसस्तये नो ललीष देवावृधानः परादात् त्वामग्ने वसूपतिम् वसूनामभिप्रवन्दे अध्वरेषु राजन् तया वाजम् वाजयन्तो जजेमाभिष्यामपृच्छुतीर्मर्त्यानाम् हव्यवानग्निरजः पिता नो विभुर्विभावा सुदृशीको अस्मे सुगार्हवत्याः सविषो दिदीह्यस्मद्र्या आत्संवीमिः स्रवांसि विशाम् कविम् विश्वदिम् मानुषीणाम् शुचिम् पावकम् घृतपृष्ठमग्निम् दिगोदारम् विश्वमिदम् दधिध्ये स देवेषु वनते वार्याणि जुषस्वाग्नयिलाया सजोषायतमानो रश्मिभिः सूर्यस्य जुषस्व नः समिधम् जातवेदा च देवान्घविरज्याय वक्षि जुष्टोदमूना अदिधिर्दुरो न जिमन्नो यज्ञमुपजाहि विद्वान् विश्वा अग्ने अभियुजो विहत्याः शत्रो यतामाभरा भोजनानि वधेन दस्यम् रहितादयस्वपजः कृण्वानस्तन्वे ये स्वायैः विवर्षयत्सहसस्पुत्र देवान् स्वो अग्ने पाहि नृतमवाजे अस्मान् वयम् ते अग्नमुक्तैर्विधेम वयम् हव्यैः पावकभद्रशोचे अस्मे रयम् विश्ववारणम् समिन् भास्मे विश्वानि द्रवीणानि धेहि अस्माकमग्ने अध्वरम् जोषस्वसहसूनोऽत्रिदस्वहव्यम् वयम् देवेषु सुकृतस्यामशर्मणानस्त्रिवरूथेन पाहि विश्वानिलो दुर्गः जातवेदस्सिन्धम् न नावादुरितादिवर्षि अग्ने अत्रिवन्नमसा गृणानो ओस्माकम् बोध्यपिता तनूनाम् यस्त्वा हृदा कीरिणा मन्यमानो मर्त्यम् मर्त्यो जोहवीमि
जातवेदो यशो अस्मासु धेहि प्रजाभिरग्ने अमृतत्वमस्याम् यस्मै त्वम् सुकृते जातवेदमुलोकमग्ने कृणवस्योनम् अश्विनम् सपुत्रिणम् वीरवन्तम् गोमनन्तम् ऋजिम्नासते स्वस्ति सुषमिध्याय सोदिषे धृतन्ती वृञ्जुहोतन अग्नये जातवेदसे नराशंसः सुषूतदीपम् यज्ञमदाभ्यः कविर्हि मधुहस्त्यः ईलितो अग्नावहेन्द्रम् चित्रमिह प्रियम् सुखैरथेभिरूतये पूर्णम् रदा विप्रथस्वाभ्या अर्कानूषत भवानः शुभ्रसादये देवीर्द्वारो विश्रायध्वम् सुप्रायनानाभूतये प्रयज्ञम् प्रणीतन सुप्रतीके वयो वृथा जह्वीऋतस्य मातरा दोषामुषा समीमहे वातस्य पद्मन्नीलिता देव्याहोदा रामनूषः इमन्नो यज्ञमागतम् इरा सरस्वती मही तिस्रो देवीर्वायो भुवाः बर्हिः सीदन्त्वसृजाः शिवस्त्वष्टविहागहि विभुः कोटाभुतत्मनाः यज्ञे यज्ञेन बुधाव यत्र वेत्थ वनस्पते देवानाम् गुह्यानामानि तत्र हव्यानि गामय स्वाहाग्नये वरुणाय स्वाहेन्द्राय स्वाहा देवेभ्यो हविः अग्नन्तम् मन्येयो वसुरस्तम् यञ्जन्ति धेनवः अस्तमर्वन्त आसवोस्तन्नित्यासो भाजिनयुषम् स्तोतृभ्याभर सो अग्निर्यो वसुगृणे संयमायन्ति धेनवः समर्वन्तो रघुद्रुवः संसुजातासः सूरययुषम् स्तोतृभ्याभर अग्निर्हि वाजिनम् विषेदधाति विश्वदर्शनिः अग्निराजे स्वाभुवंस प्रीतो यादिवार्यमिषम् स्तोतृभ्याभर आये अग्नयिधीमहि द्युमन्तम् देवाजनम् यद्धस्यादेपनीयसी सनिधीरयसि जरीषम् स्तोतृभ्याभर आदे अग्नर्जाहरिशुक्रस्य शोचिषस्पते सुश्चन्द्रदस्मविस्पते हव्यभाक्तुभ्यम् भूयत इषम् स्तोतृभ्याभर प्रोत्ये अग्नयोऽग्निषुविश्वम् पुष्यन्ति वार्यम् ये हिन्विलेतयिन्विलेतयीषण्यम् चानुषगिषम् स्तोतृभ्याभर तपत्ये अग्ने अर्चयो महिव्राधन्त वाजिनाः ये पत्वाभिः सभानाम् प्रजाभुरम् तगोनामिषम् स्तोतृभ्याभर नभानो अग्नाभर स्तोतृभ्यः सुक्षितीर्षाः ते स्यामयानृजुस्त्वादूदासोदमेदमयिषम् स्तोतृभ्याभर उभेशुश्चन्द्रसर्पिषो दर्वी श्रीणीष आसनि उतो न उत्पूर्या उच्चेषु सपसस्पतयिषम् स्तोतृभ्याभर एवाग्निमाजुर्जमर्गीर्भिर्यज्ञेभिरानुषक् दधदस्मे सुवीर्यमुदत्यदास्वश्यमिषम् स्तोतृभ्याभर सखायः संवः संयञ्चमिषम् स्तोमम् चाग्नये वर्षिष्ठायक्षितीनामूर्जो नप्त्रे सरस्वते कुत्राचिद्यस्य समृतौ रण्वानरो निषदने अर्हन्तश्चिद्यमिन्धते संजनयन्ति जन्तवाः संयदिषो वनामहे सम्भव्यामानुषाणाम् उत द्युम्नस्य सवसरितस्य रश्मिमाददे
तस्मागृणोति केतुमानक्तम् चिद्दूर आसते पावको यद्वनस्पतीन् तस्माभिनात्यजराः अपस्मयस्य वेषणे स्वेदम् पथिषु जुह्वति अभीमहस्वजेन्यम् भूमा पृष्ठेव रुरुः यम् मत्यः पुरस्पृहम् विदद्विश्वस्य धायसे प्रस्वादनम् विदूनामस्ततादिम् चिदाजवेः सहिष्णाधन्वाक्षीदम् दादानरात्यापसुः हिरस्मस्वस्सुचेतन् रघुरणीभृष्टदपिडिः सुजुष्मयस्माः अत्रिवत्प्रस्वधीति वरीयते सुशूरसूतमाता क्राणायतानसे भगम् आयस्ते सर्पिरासुते ग्नेशमस्तिधायसे ऐषुद्युम्नमुतस्रवः चित्तम् मत्येषुधाः इति जन्मन्युमद्रिजस्वादाः तमापसुन्ददे आदग्ने अपृणतोद्विश्वासह्यास्तस्यो निषस्वासह्यान्रेण वामग्निर्ताजपः समीधिरे प्रत्रम् रत्नासभूतये सहस्कृत पुनस्तुण्डम् जगदम् विश्वधाय सन्दमोनम् गृहपतिम् वरेण्यम् वामग्ने अतिथिम् पूर्जम् विशस्सोतिष्केशम् गृहपतिम् निषेधिरे बृहत्केतुम् पुरुरूपम् धनस्कृतम् सुसन्मानम् सुवसञ्चरद्विषम् वामग्ने मानुषीरीलते विशोहोत्राविधम् विवीचिम् रत्नधातमम् गुहासन्तम् सुभगविश्वदर्शनम् तु विश्वरसम् सुयजम् गतश्रियम् वामग्ने नसिम् विश्वदागतम् येभ्यगृणन्तो नमसोपसेदिम सनोजुषस्व समिधानो अङ्गिरो देवो मत्तस्य यशसा सुधीतिभिः त्वमग्ने पुरुरूपो विषेविषेपयो दधासि प्रत्नथा पुरुष्टुत पुरोऽन्यन्नासहसा विराजसि त्विषस्वादे त्विषाणस्य नादृशे वामग्ने समिधानम् यविष्टदेवादूतम् चक्रिरेहव्यवाहनम् पुरुद्रज सङ्घृतयो निमाहूतम् त्वेषम् चक्षुर्दधिरे चोदयन्मति वामग्ने प्रतिमाहूतम् घृतैः स्वम् नायवः सुषमिधा समीधिरे समावृधानपोषाधिभिरुक्षितो ओभिद्गयाम् शिवार्थिवावितिष्ठसे भद्रम् नो अपि वातयमनाः ॐ हरिः ॐ वामग्ने अविष्मन्तो देवम् वत्तासयीलते मन्ये त्वा जातवेदसंसहव्यावक्ष्यानुषक् अग्निर्होतारास्वक्षयस्य वृक्तपरिहिषः संयज्ञासश्चरन्ति यम् संवाजासस्रवस्य वाः उदस्मयम् शिशुम् यथा न पञ्चनिष्ठारणी भर्तारम् मानुषीणाभिधिशामग्निम् स्वध्वरम् उतस्मदुर्गृहीयसे पुत्रो नः क्वार्याणाम् गुरुयो दग्धा शिवनाग्नेः पशुर्नयपसे अधस्मयस्यार्चयः सम्यक् संयन्ति धूमिनाः यदि महत्कृतो दिव्युपध्वादे बधमति शिशीले ध्वादरी यथा तपाहमग्नभूतिभिर्मित्रस्य च प्रशस्तिभिः द्वेषो युधो न दूरिता दुर्जाममत्यानाम् तन्नो अग्ने अभीनरो रयम् सहस्वाभरात् सक्षेपयत्सपोषयद्भुवद्वाजस्य सातज उतैधि पृत्सुनो वृधे अग्नवो जिष्ठमाभरद्युम् नमस्मभ्यमध्रिगो
ऋणो राजापरीणसारत्सिवाजाय पन्था त्वन्नो अग्ने अद्भुतक्रत्वा दक्षस्य मंहना त्वे सूर्या अमारुहत्क्राणामित्रो न यज्ञियाः त्वन्नो अग्नयेषाङ्गयम् पुष्टिम् च वर्धय ये स्तोमेभिः प्रसूरजो नरो मघान्यानसुः ये अग्ने चन्द्रते गिरः शुम्भन्त्यस्वराधसः सुष्मेभिः सुष्मिनो नरो दिवश्चिद्येषाम् बृहत्सु कीर्तिर्बोधदित्मना तमर्त्ये अग्ने अर्चयो भ्राजम् तोयन्ति धृष्णुजा परिज्ञानो न विद्युतस्वानो रथो न वाजयुः नूनो अग्नभूतये सबाधसश्च रातये अस्माकासश्च सूरजो विश्वासास्तरीषणि तन्नो अग्ने अङ्गिरस्तुतस्तवानाभर होदर्विभ्वासहम् त्रयम् स्तोतृभ्यस्तव सेचन उतैधि पृत्सुनो वृधे जनस्य गोपा जनिष्ठजाग्रीभिरग्निः सुदक्षः सुपिता जनव्यासे घृतप्रातीको बृहतादिविस्पृशाद्युमद्विभादिभरतेभ्यः शुचिः यज्ञस्य केतुम् प्रथमम् पुरोहितमग्निर्नरस्पृशधस्ते समीधिरे इन्द्रेण देवैः सरथम् स बर्हिषि सीदन्निहोता यथाय सुक्रतुः असंमृष्टो जागसे मात्रोः शुचर्मन्त्रः कविरुदतिष्ठो विवस्वतः घृतेन त्वा वर्धयन्नग्न आहूतधूमस्ते केतुरभवद्दिविश्रुतः अग्निर्नो यज्ञमुपवेदु साधुजाग्निर्नरो बिभरन्ते गृहे गृहे अग्निर्दूतो अभवद्धव्यवाहनोऽग्निम् वृणानावृणते कविक्रतुम् तुभ्येदमग्ने मधुमत्तमम् वचस्तुभ्यम् मनीषायमस्तु संहृते त्वाङ्गिरस्सिन्धुविभावनीर्महीरावृणन्ति सवसा वर्धयन्ति च त्वामग्ने अङ्गीरसो गुहाहितमन्नविन्दन्च्छिश्रियाणम् वने वने सजायसे मध्यमानः सहो महत्त्वामाहुस्वहस्पुत्रमङ्गिरः प्राग्नये बृहते यज्ञियाय ऋतस्य वृष्णे असूराय मन्म घृतन्न यज्ञास्ये ये सुपूतम् गिरम् भरे विषभाज प्रतीचीम् ऋतम् चीकिद्वर्गमिच्चीकिद्धृतस्य धारा अनुतृन्धि पूर्वीः नाहम् जातुम् सहसा नध्वजेन ऋतम् स पाम्यऋषस्य वृष्णाः अयानो अग्नऋतयम् ऋतेन भुवो न वेदाभुजतस्य नव्याः वेदा मे देवऋतुपाऋतूनाम् नाहम् पतिम् सनिसुरस्य राजः केने अग्ने रिपवे बन्धनासः के पाजवः सनिषन्तद्युमन्ताः के दासिमग्ने अनृतस्य पान्तिकासतोवचसः सन्ति गोपाः सखायस्ते विषूणा अग्नयेते शिवासः सन्तो असीवा अभूवन् अधूर्षतः स्वयमेते वचोभिर्ऋजूयते वृजिनानि ब्रुवन्ताः यस्ते अग्ने नमसा यज्ञमीट्ट ऋतम् सपात्य ऋषस्य वृष्णाः तस्य क्षयः पृथुरा साधुरेषु प्रसर्षाणस्य नहूरस्य शेषाः अर्चन्तस्वाहवामहेऽर्चन्तः समीधीमहि अग्ने अर्चन्तभूतये अग्ने स्तोमम् मनामहे सिद्धमद्यति विस्पृशाः देवस्य द्रविणस्य वाह अग्निर्जूषतनो गिरो होतायो मानुषेष्वा स यक्षद्दै व्यञ्जनम् त्वमग्ने
सप्रथा असि जुष्टोः तावरेण्यः त्वया यज्ञम् वितन्वते त्वामग्ने वाजसातमम् विप्रावर्धन्ति सुष्टुतम् स नो रास्वसुवीर्यम् अग्ने नेमिररान्तीव देवान् सम्परिभूरसि आराधश्चित्रविञ्जसे अग्निम् स्तोमेन बोधय समिधानो अमर्त्यम् हव्या देवेषु नो दधत् तमध्वरेष्वीलते देवम् मत्ता अमर्त्यम् ज्येष्ठम् मानुषे जने तम् हि तस्वन्तईलते श्रुता देवम् घृतस्तुता अग्निम् हव्याय बोधवे अग्निर्जातो आरोचदघ्नन्दस्यो ज्योतिषातमाः अभिन्दद्गा अपस्वाः अग्निवीणेण्यम् कविम् घृतपृष्टम् सपर्यत वेदु मे शृणबद्धवम् अग्निम् घृतेन वावृधस्तोमेभिर्विश्वदर्शनिम् स्वाधीभिर्वचस्विभिः प्रभेदसे कवजे वेद्यायगिरम्भरे यशसे पूर्याय घृतप्रसक्तो असुरः सुसेवो राजो धत्ता धरुणो वस्वो अग्निः घृतेन ऋतम् धर्मम् धारयन्त यज्ञस्य साके परमेव्यो मन्ने दिवो धर्मम् धर्णे सेजुषोण्ड्रे जातैरजाताम् अभिजेन रक्षुः भोजुवस्तन्वस्तन्वते विवयो महद्दुष्टरम् पूर्याय संवतो नवजातस्तुर्यात्सिंहन्न क्रुद्धमभितः परिष्टुः मादेवयद्भरसे पप्रधानो जनम् जनन्धाजसे चक्षसे च भयो जलसे गद्दधानः परित्मना विषुरूपो जिगासि वाजो नुते सपसस्वात्वम् तमुरुन्दोहम् धर्णम् देवराजः पदन्नदाजर्गुहादधानो महो राजे चिदयन्नत्रीमस्वः बृहद्वजो हि भानवेर्चा देवानाग्नये यम् मित्रन्न प्रदत्तिभिर्मत्ता सोदधिरे पुरः स हिद्युभिर्जनानाम् गोतारक्षस्य बाह्वोः विहव्यमग्निरानुषग्भगो न वारमृण्वति अस्य स्तोमे मघो नः सख्ये वृद्धसोऽजिषः विश्वायस्मिन् तु विश्वनि समर्ये सुष्मादधुः अधार्यग्नयेषाम् सुवीर्यस्य मह्मनाः तमिद्यक्वन्नरोदसी परिश्रवो बभूवतुः नूनये हि वार्यमग्ने गृहाण आभर ये भयम् ये च सूरयः स्वस्ति धामहे सचोदैधि पृत्सुनो वृधे आयज्ञैर्देवमत्यजित्थागव्याम् समूतये अग्निम् कृते स्वध्वरे पूर्वीलीतावसे अस्य हि स्वयसस्तर आसाविधर्मन्मन्यसे अन्नाकम् चित्रशोचिषम् मन्द्रम् परो मनीषया अस्य वासावु अर्चिषाय आयुक्ततुजा गिरा जीवोनयस्य वेदसा बृहच्छोदम् चर्चयाः अस्य क्रत्वा विचेदसो दस्मस्य वसुरधा अथा विश्वासुहव्योऽग्निर्विक्षुप्रशस्यते नूनयिद्धिवार्यमाससदन्तसूरजाः ऊर्जो न पादभिष्टये पाहि सग्धिः स्वस्तय उतैधि वृत्सुनो वृधे प्रातरग्निः पूरुप्रियो विशस्तवेदादिधिः विश्वाहारियो अमर्त्यो हव्यामर्त्येषुरण्यति द्विताय वृत्रवाहसे स्वस्य दक्षस्य मह्मना इन्दम् स धत्वानुषक्स्तोताचित्ते अमर्त्य तम्मो दीर्घायुशोचिषम् गिराहुवे मघोनाम्
अरिष्टो येषाम् रसोऽब्जस्वदावन्नीयते चित्रावाजेषु दिधितिलासन्नुक्थापान्त्रिये स्तीर्णम् बर्हि स्वर्णरे स्रवांसि दधिरे परि ये मे पञ्चाशतम् ददुरश्वानाम् सधस्तूति युमदग्ने महिश्रवो बृहत्क्रीधिमघोनाम् नृपतमृतनृणाम् अभ्यवस्ताः प्रजायन्ते प्रभव्रेर्भवृश्चिकेत उपस्थे मातुर्विचष्टे जुहुरे विचिदयन्तो निमिषम् भ्रम्णम् पान्ति आदृढाम् पुरम् विविशुः आश्वैत्रेयस्य जन्तवोऽद्युमद्वर्धन्त कृष्टयाः निष्कग्रीवो बृहदुग्धजेनामध्वारवायुः नियम् दुग्धन्नकाम्यमजामिजाम्योः सचा धर्मो न वाजखरो दब्धस्य स्वतोदभाः क्रीडन्नो रस्मा भूवः सम्भस्मना वायुना वेवीदानः ताश्च चन्द्रषजो न दिग्माः सुशंसिता वक्ष्यो वक्षणे स्थाः यमग्ने वाजसा तमत्वम् चिन्मन्यसे रयम् तन्नो गीर्भिः सवाह्यम् देवत्रापनजायुजम् ये अग्ने नेरयन्ति ते वृद्धा उग्रस्य शवसः अपद्वेषो अपह्वरोऽन्यव्रतस्य सश्चिरे होतारन्तावृणीमहेऽग्ने दक्षस्य साधनम् यज्ञेषु पूर्व्यम् गिरा प्रयस्वन्तो हवामहे इच्छा यथातभूतये सहसामन्दिवे दिवे राजऋताय सुक्रतो गोभिष्यामसधमादो वीरैः स्यामसधमादाः मनुष्वत्वानि धीमहि मनुष्वत्समिधीमहि अग्ने मनुष्वदङ्गिरो देवान् देवयते यज त्वम् इमानुषे जनेऽग्ने सुप्रीतयुध्यसे सृजस्त्वायम् चारुषत्सुजातसर्पीरासुते त्वाम् विश्वे सजोषसो देवासो दूतमक्रत सपर्यन्तस्त्वाकवे यज्ञेषु देवमीलते देवम् वो देवयज्ञयाग्निमीलीतमर्त्याः समिद्धः शुक्रदीजिह्ृजस्य योनिमासदः सदस्य योनिमासदः प्रविष्टसामन्नत्रिपदच्चापावकसो जुषे यो अध्वरेष्वीढ्यो होता मन्त्रतमोभिषि ज्ञा अग्निम् जातवेदसम् दधाता देवमृत्विजम् प्रयज्ञये त्वानुषगद्या देवव्यचस्तमः चिकित्विन्मानसम् त्वा देवम् मर्ता सभूतये वरेण्यस्य देव स यिजानासो अमन्महि अग्ने चिकिद्ध्या अस्य न जिनम् वचः सहस्य तन्त्वा सुतिप्रलम्बते स्तोमैर्वर्धन्त्यत्र योगीर्भिः शुम्भन्त्यद्रजः अग्ने सहन्तमाभारद्युम्नस्य प्रासहारयम् विश्वायश्चर्षणीरभ्या आसावाजेषु सासहत् अवमग्ने मृतनाथहम् त्रयम् सहस्वाभरा त्वम् हि सत्यो अद्भूतो दाता वाजस्य गोमतः विश्वे हित्वा सजोषसो जनासो वृक्तपर्हिणः होतारम् सद्मसुप्रियम् यन्ति वार्याः पुरु सहिष्मा विश्वदर्शनिरभिमादिसहो दधे अग्नयेषु क्षयेष्वारेवन्नः शुक्रदीदियुमत्पावकदीदिः अग्ने त्वम् नो अन्तमबुधत्राता शिवो भवावरूच्याः वसूरग्निर्वसुस्रवा अच्छा रक्षज्युमत्तमम् रयुन्दाः
तनो बोधिश्रुतिहवमरुष्याणो अगागतस्समस्मात् तन्वासो तिष्ठति दिवः सुम्नाय नूनमीमहे सखिभ्यः अच्छावो अग्निमवसे देवम् गासिषनो वसूः गासत्पुत्रवेषूनामृता वा परिषदि द्विषः स हि सत्योऽयम् पूर्वे चिद्देवासश्चिद्यमीधिरे होदारम् मन्त्रजिह्वमित्सु धीतिभिर्विभावासुम् स नो धीति वरिष्ठया श्रेष्ठया च सुपत्या अग्ने राजोजीदीहिनः सुवृत्तिभिर्वरेण्य अग्निर्देवेषु राजत्यग्निर्मर्देष्वाविशन् अग्निर्नो हव्यवहनोऽग्निम् दीभिः स पर्यत अग्निस्तु विश्रावस्तमम् तुमि ब्रह्माणमुत्तमम् अतूर्तम् श्रावयत्पतिम् पुत्रम् ददाति दासुषे अग्निर्ददाति सत्पतिम् सासाहयो युधागृभिः अग्निरत्यम् रघुष्यतम् चेतारमपराजितम् यद्वाहिष्ठम् तदग्नये बृहदर्च विभावसो महीषी वद्वद्रयस्तद्वाजाबुदीरते तवद्युमन्तो अर्चयो ग्रावेवोच्यते बृहत् उतो ते तन्यतुर्यथा स्वानो अर्थत्मनादिवः एवाम् अग्निम् वसूयवः सहसानम् ववन्दिव स नो विश्वादिद्विषः परुषम् नावेव सुक्रतुः अग्नेः पावकरोजिषा मन्त्रयाः देवजिह्वया आदेवान् वक्षियक्षी च तम्वाघृतस्नवीमहे चित्रभानो स्वदृशम् देवाम् आवीतयेवः वीतिहोत्रम् पागवे जुमन्तम् समीधीमहि अग्ने बृहन्तमध्वरे अग्ने विश्वेऽभिलागहि देवेभिर्हव्यदातये होतारम् पावृणीमहे यजमानाय सुन्दराग्ने सुवीर्यम् वः देवैरासत्सि बर्हिषि समिधानः सहस्रजिदग्ने धर्माणि पुष्यसि देवानाम् दूतमुख्याः ज्ञा अग्निम् जातवेदसंहोत्रवाहम् जविष्ठ्यम् दधाता देववृत्विजम् प्रयज्ञये त्वानुषगज्या देवव्यतस्तमः श्रीतबर्हिरासते एदम् मरुतो अश्विना मित्रस्यीदन्तु वरुणः देवासः सर्वया विशा